वचसा सततम् वदनीयम् लोकहितं मम करणीयम् न भोगभवने रमणीयम् न च सुखशयने शयनीयम् अहर्निशं जागरणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् न चातु दुःखं गणनीयम् न च निजसौख्यं मननीयम् कार्यक्षेत्रे त्वरणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् दुःखसागरे तरणीयम् कष्टपर्वते चरणीयम् विपत्तिविपिने भ्रमणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् गहनारण्ये घनान्धकारे बन्धुजनाये सिता गह्वरे तत्र मया सञ्चरणीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् एवमेव प्रकारे अभ्यासं कुर्वन्तु, सम्यक् भविष्यति। अस्तु, इदानीं पठामः। यथा
महोदयः आकाशः सतीन्द्रः अहं महोदयम् आकाशं सतीन्द्रं च पश्यामि अहं व्यजनं वक्रदीपं भित्तिफलकं च पश्यामि अहं चषकं पत्रं क्रीडापत्रं च स्वीकरोमि समीचीनं पुनः अहं चषकं दन्तफेनं तालं च स्वीकरोमि अथवा नयामि समीचीनं पुनः अहं आचार्यं जनकं जननीं च नमामि समीचीनम् अहं चायं दुग्धं जलं च पिबामि स्पष्टम् इदानीं वाक्यानि वक्तुं शक्नुवन्ति अहम् अध्यापकः अहं बोधनं शोधकार्यं परिपालनकार्यं च बोधनम् अहं प्रातःकाले क्रीडां अल्पाहारं स्नानं च करोमि परिपालनकार्यं किम् अस्ति अड्मिनिस्ट्रेशन् अहम् पुस्तकं वृत्तपत्रकं च पठामि च पठामि अहं हरिद्वारं ऋषिकेशं देहरादूनं च गच्छामि उत्तमं अहं प्रातःकाले गीता रामायणं च दुर्गासप्ततिं च पठामि अहं हिन्दी आङ्ग्ल संस्कृत च वदामि हिन्दीम् आङ्ग्लं संस्कृतं च वदामि अहं हरिद्वारं संस्कृतं गणितं च पठामि बालकं छात्रं मम पितुः पुत्रं च अस्मि अहं बालकः छात्रः मम पितुः पुत्रः च अस्मि वाक्यं शुद्धमस्ति विभक्ति अपि अपि यथा अस्ति यथा अहं जलं पिबामि चायम् अपि पिबामि अपि आल्सो इति आङ्ग्लभाषायां खादामि बहु सोमनं इतो हा महोदय अहं पत्रकं लेखनी च पठामि इतोपि यथा किमस्ति अहं कालिदासस्य बाणभट्टस्य पुनः माघस्य च जीवनीं पठामि अथवा जीवनवृत्तं पठामि एवं प्रकारेण अपि वक्तुं शक्नुवन्ति महोदय वयम् अहं क्रिया अनिक्रिया प्रयोगं करोति च न क्रियां क्रीडामि पठामि लिखामि च शयनं करामि कियदपि अहं पठामि लिखामि गच्छामि धावामि च अन्तिमे च बहु सुखम् इतोपि पिबामि अहं खादामि दुग्धं तु पिबति फलमपि पिबति फलरसं पिबामि पुनः अहम् आम्ररसं
सेव रसम द्राक्षा रसम च पिबामि। अहम कृष्ण राम विष्णु च नमामि। हाँ महोदय अहम रात्रि काले शयनम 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 च छात्र शिक्षक अधिष्ठावर्ग संस्कृत ज्ञानार्थम ज्ञानार्जनम आगच्छन्ति। बहुत सुंदर। अत्र छात्र शिक्षक वक्ता संस्कृत ज्ञानार्थम आगच्छन्ति। अहम बालकः बालिकाः शिक्षकः भिन्नं भविष्यति। अहं बालकस्य कृते तत् अग्रे पुनः बालकस्य कृते बालिकायाः कृते शिक्षकस्य कृते च पुस्तकं ददामि। भवती वदति संस्कृतम् आङ्ग्लभाषां हिन्दीं च लिखामि। उत्तमम्। अहम् एकं सेवं द्वे केले च खादामि। अहम् एकं सेवं कदलीफलद्वयं च खादामि। बहु सुन्दरं। अहं जलं भोजनं जलं च दास्यामि। त्यक्ष्यामि त्यक्ष्यामि भविष्यत्काले। समीचीनम्। इदानीं पर्याप्तम्, अग्रे चलामः। यथा पिपासा अस्ति अतः जलं पिबामि। स्पष्टं। पिपासा अस्ति अतः जलं पिबामि। ध्वनिः न आगच्छति अतः ध्वनिग्राहकस्य प्रयोगं करोमि। समीचीनम्। अहं बुभुक्षामि अतः भोजनं करिष्यामि। अहं बुभुक्षामि अथवा बुभुक्षा अस्ति अतः भोजनं करोमि। इच्छा अस्ति अतः संस्कृतं पठामि। समीचीनम्। इतोपि वाक्यानि वदामि। अहं सर्पं पश्यामि अतः इतः धावामि। अहं सर्पं पश्यामि अतः धावामि। बहु उत्तमम्। इतोपि अतः परीक्षा अस्ति अतः अहं पठामि। बहु परीक्षा अस्ति अतः अहं पठामि। मम सृजनरचना सम्यक् अस्ति अतः अहं लिखामि। मम अभियान्त्रिकी अथवा प्रबन्धन इति अध्ययने इच्छा अस्ति अतः अहं पठामि। बहु शोभनं। भवतः का इच्छा अस्ति? बुभुक्षा पिपासा अतः व्यजनं चलति। रात्रिकालः अस्ति अतः दीपः ज्वलति। समीचीनम्। अहं प्रतिदिनं क्रीडामि अहं तीव्रं धावामि। अहं प्रतिदिनं क्रीडामि अतः तीव्रं धावामि अथवा अहं प्रतिदिनं धावामि अतः तीव्रं धावामि। अहम् आलस्यम् अस्मि अतः अहम् आलसः अस्मि अतः शयनं करोमि। बहु शोभनं। यदि कोऽपि प्रश्नः पृच्छति भवतः अत्र किमर्थं करोतु अहम् अत्र क्रीडां करोतु अतः अस्ति समयः अस्ति वा? अहं क्रीडां करोमि अतः अत्र आगतवान्। यदि कोऽपि पृच्छति भवान् अत्र किमर्थम् आगतवान्? अहं क्रीडितुम् इच्छामि अतः अत्र आगतवान्। अहं पठितुम् इच्छामि अतः अत्र आगतवान्।
अतः अहम् लेखितुम् इच्छामि अतः पत्रकम् इच्छामि। अहम् प्रातः काले न उत्तिष्ठामि अतः अहम् प्रतिदिनं कक्षाय विलम्बेन गच्छामि। बहु सम्यक्। अग्रे चलामः इदानीं यथा कुत्र पश्यामि उपयोगं कुर्वन्ति कुत्र पश्यामि दृश्य तत्र अन्येषु भवति यथा द्रक्ष्यति भविष्यत्काले वर्तमानकाले पश्यामि और यथा भूतकाले अपश्यम् अथवा दृष्टवान् तद् परिवर्तनं भवति व्याकरणी संरचना। भवतु श्वः अवकाशः अस्ति अतः अहं हरिद्वारभ्रमणं गच्छामि भ्रमणाय गच्छामि समीचीनम् इदानीम् एव यथा अहं संस्कृतम् एव पठामि अहं जलम् एव पिबामि इत्युक्ते दुग्धं न पिबामि अहं जलम् एव पिबामि अहं संस्कृतम् एव पठामि अहं गणितम् एव अहं संस्कृतम् एव वदामि अहं यथा तत्र दूरदर्शने नाटकानि आगच्छन्ति अहं किं नाटकं जोधा अकबर धारावाहिकम् एव पश्यामि बहुशोभनं अहं शाकाहारम् एव खादामि बहुशोभनं अहं पौष्टिकं भोजनम् एव खादामि अहम् आम्ररसम् एव पिबामि अहं सेवरसम् एव पिबामि अहं पठनम् एव इच्छामि। भवान् केवलं संस्कृतभाषायां वदति अहं केवलं संस्कृतम् एव वदामि भवान् केवलं हिन्दीभाषायां भाषस्य प्रयोगं न करोति न यदा करोमि तदा हिन्दीम् एव वदामि यदा संस्कृतं वदामि तदा संस्कृतम् एव वदामि सम्यक् इतोपि अहं शिक्षकम् एव शृणोमि अहं शिक्षकम् एव शृणोमि पादकन्दुकम् एव क्रीडामि बहु उत्तमम् अहं पादकन्दुकम् एव क्रीडामि उत्तमम् इतोपि स एक एव प्रभुः अद्वितीयः बहु उत्तमम् एक एव खलामानि वने वसति चातकं बहु सुवनम् इतोपि अहं मन्दमेव गच्छामि अहं मन्दम् एव गच्छामि अहं सर्वदा तीव्रम् एव गच्छामि अहं सर्वदा बैक् यानेन एव गच्छामि अहं सदा बस् यानेन एव गच्छामि अहं सदा रेल यानेन एव गच्छामि एवं प्रकारे सः रविवासरे एव स्नानं करोति समीचीनम् इदानीम् अग्रे चलामः यथा गत शनिवासरे अपि अभवत् यथा जय जवान जय किसान इति लालबहादुरशास्त्री महोदयः उक्तवान् तत् समीचीनं जय जवान जय किसान जय विज्ञान इति अटल बिहारी महोदयः उक्तवान् तुम मुझे खून दो मैं तुम्हें आजादी दूंगा उक्तवान् यथा तद् शिवराजजी कार्यं वा साधेयं देहं वा पातेयम् इति शिवाजी उक्तवान् समीचीनम् उक्तवान् किम् उक्तवान् कार्यं वा साधेयं देहं वा पातेयम् इतोपि इति इत्युक्ते ऐसा ऐसा लाल बहादुर शास्त्री जी ने उक्तवान् शिवाजी ने जो भाव उसका अच्छा कार्यं वा साधेयं
तस्य अर्थमस्ति अहम् कार्यम् वा साधेयम् देहम् वा पातेयम्। अर्थात् अहम् या तो कार्य की सिद्धि करिष्यामि नो चेत् देहस्य त्यागम् करिष्यामि। समीचीनम्। कार्यस्य सिद्धि एव मम जीवनस्य लक्ष्यम्। तन्निमित्तं शरीरस्य त्यागं भवेत्, चिन्ता मास्तु। स्वच्छ भारत अभियान इति नरेंद्र मोदी महोदयः प्रारम्भं कृतवान्। अथवा सम्पूर्णं भारतं स्वच्छं भवेत् इति नरेंद्र मोदी महोदयः उक्तवान्। बहु शोभनम्। बहु शोभनम्। इतोपि इति तु संस्कृत क्लब आईआईटी इति समूह संस्कृत शिविरं प्रारंभं कृतवान्। अथवा श्रमं विना किमपि न साध्यम् इति भारतीय प्रौद्योगिकी संस्थान इति अस्य ध्येयवाक्यम् अस्ति। ध्येयवाक्यम् योगक्षेमं वहाम्यम् इति श्रीकृष्णः भगवद्गीतायाम् उक्तवान्। समूहः संस्कृते। पुनः अहं युद्धं न करिष्यामि इति अर्जुनः उक्तवान्। भवान् युद्धं करोतु इति श्रीकृष्णः उक्तवान्। समीचीनम्। इतोपि वदन्ति उक्तवान्। बहु सूचनम्। अहिंसा परमो धर्मः इति महात्मा गांधी महोदयस्य जीवनस्य ध्येयम् अथवा महात्मा बुद्धः उक्तवान्। स्पष्टम् इदानीम्। मेघ अस्ति इति वर्षा न मेघः अस्ति अतः वर्षा भवति, वृष्टिः भवति। मेघः दृश्यते इति कारणमस्ति वृष्टिः भविष्यति। अस्तु। ऐसा कारण है कि वृष्टिः भो इति। अस्तु। इतोपि वदन्ति। अग्रे चलामः। अग्रे चलामः। अस्तु। यदि इच्छा अस्ति, यदि इच्छा अस्ति तर्हि जलं पिबतु। यदि इच्छा अस्ति तर्हि पुस्तकं पठतु। यदि इच्छा अस्ति तर्हि वाक्यं वदतु। यदि स्मरणं न भवति तर्हि लेखनं करोतु। यदि भाषायाः परिष्कारम् इच्छति तर्हि शीघ्रं वाक्यं वदतु। यदि जीवने सफलताम् इच्छति तर्हि परिश्रमं करोतु। समीचीनम्। स्पष्टम् अवगतं वा? न अवगत? पुनः करोमि। अस्तु। यदि घर्मः लगति, घर्मः यदि घर्मः लगति तर्हि
व्यजनम चालयतु। समीचीनम्। यदि वाक्यं वक्तुम् इच्छति तर्हि परिश्रमं करोतु, यदि पत्रकम् इच्छति तर्हि स्वीकरोतु। समीचीनम्। इदानीं स्पष्टं वा भवत्? जलं पिबतु। बहु सम्यक्। यदि बुभुक्षा अस्ति तर्हि भोजनं खादतु। यदि दुग्धम् अस्ति तर्हि क्षीरं निर्माणं क्षीरनिर्माणं भवतु। बहु शोभनम्। इतोपि शीघ्रं शीघ्रं वदन्तु। अग्रे चलामः। यदि निद्रा आगच्छति तर्हि शयनं करोतु। यदि निद्रा आगच्छति तर्हि शयनं करोतु। यदि इच्छा नास्ति तर्हि गच्छतु, यदि इच्छा अस्ति तर्हि आगच्छतु। समीचीनम्। तो इदानीं यथा यथा श्रीकृष्णः आदेशं ददाति, यथा श्रीकृष्णः आदेशं ददाति तथा अर्जुनः करोति। बहु शोभनम्। करोति। यथा श्रीकृष्णः आदेशं ददाति तथा अर्जुनः करोति। यथा राजा भवति तथा प्रजा अपि भवति। समीचीनम्। यथा मानवः परिश्रमं करोति तथा फलं प्राप्नोति। स्पष्टम् अभवत् वा? किञ्चित् अन्य वाक्यानि वाक्यानि यथा यथा निर्यासः अस्ति, यथा निर्यासः अस्ति तथा दन्तफेनः नास्ति, यथा निर्यासः अस्ति तथा दन्तफेनः नास्ति। अभवत् न वा स्पष्टम्? यथा यथा अत्र लिखितम् अस्ति तथा अहं न लिखितुं शक्नोमि, यथा महोदयः वाक्यं वदति तथा अहं न वदामि। स्पष्टं वा न? यतः मानवं संगति तथा मानवः भवति, तो जैसी संगति वैसी। यथा मानवः संगतिं करोति तथा भवति। यथा गजः यथा गजः चलति तथा शशकः न चलति, यथा सिंहः गर्जति तथा अहं न गर्जामि, यथा एषः पठति अहं तथा अहं न पठामि। इदानीं स्पष्टम् अभवत्? स्पष्टं। जैसे और वैसे, यथा जैसे तथा। इदानीं स्पष्टम्? अस्तु, अग्रे चलामः। यथा स्वीकरोति वा? वयं प्रतिदिनम् अस्माकं दिनचर्या भवति, दिनचर्या भवति तत् संस्कृतेन दिनचर्या इति उच्यते, दिनचर्या अपि वक्तुं शक्यते। यथा सर्वे पश्यन्ति, सभी को दिखाई देता अस्ति। सर्वप्रथमम् अस्ति प्रातः, अत्र एकमस्ति प्रातः। प्रातः पञ्चवादने पुनः योजकचिह्नं षड्वादने, अग्रे योगासनं। यथा चिन्तयतु आकाशः, आकाशः प्रातः पञ्चवादनतः षड्वादनपर्यन्तं योगासनं करोति। आकाशः प्रातः पञ्चवादनतः षड्वादनपर्यन्तं योगासनं करोति। पुनः वदतु। यथा भवान् अस्ति, भवान् प्रातः
पञ्चवादनतः षड्वादन पर्यन्तं योगासनं करोति। समीचीनम्। आकाशः सार्ध षड्वादनतः सप्तवादन पर्यन्तं अध्ययनं करोति। कः सार्ध षड्वादनतः सप्तवादन पर्यन्तं अध्ययनं करोति? आकाशः सार्ध सप्तवादनतः अष्टवादन पर्यन्तं स्नानं करोति। आकाशः अहं पादं तः
केशं पर्यन्तं स्नानं करोमि। हाँ, पादतः केश पर्यन्तं। हाँ, अहं तालतः मालतः मस्तिष्क पर्यन्तं स्वस्थम्। हाँ, स्वस्थम् अस्मि बोधोऽहम्। हाँ, अग्रे यथा किं भवति वयं गच्छामि यथा अहं सोमवासरतः शुक्रवासरपर्यन्तं देहलीं गच्छामि अथवा देहली नगरे भविष्यामि या निवसामि। समीचीनम्। यथा अहं प्रातः दशवादनतः द्विवादनपर्यन्तं द्वितीय विभागे पठामि। स्पष्टम्। वदन्तु इदानीं वाक्यम्। अस्माकं विद्यालये अश्वादनतः एक बार एक बार पर्यंत कक्षा होती। अस्तु, एतस्य स्व एकवारं पुनः अभ्यासं करिष्यामः। कथां श्रावयामि। समीचीनं। महोदय, अहं इतस्तः द्रष्टुं शक्नोमि। अहम् इतः तत्र पर्यन्तं तत्र पर्यन्तं न यहाँ से वहाँ तक इति जब वहाँ से होगा ततः अत्र पर्यन्तं इतः तत्र ततः इतः तत्र ततः अत्र जहाँ से लगेगा उसमें तह आएगा। पल्लव भ्राता रात्रि अष्टवादनतः रात्र एकादशवादनतः शयनं करोति। वदन पर्यन्तं शयनं करोति। बहु सम्यक्। वयं जम्मू कश्मीरतः कन्याकुमारी पर्यन्तं अरुणाचल प्रदेशतः गुजरात पर्यन्तं च एक राष्ट्रं अनुभूति कृतवन्तः कुर्मः अपि। समीचीनम्। इदानीम् एकां कथां श्रावयामि, पुनः वयं सर्वेपि एकस्याः कथायाः निर्माणं करिष्यामः। समीचीनं। मिलित्वा पूर्वम् अहं श्रावयामि। एकं वनम् अस्ति अथवा आसीत् अपि पठितवन्तः। एकं वनम् आसीत्, वने एकः सिंहः आसीत्। समीचीनम्। सः प्रतिदिनम् अनेकान् जीवान् खादति स्म। वने बहवः जन्तवः भवन्ति, अनेकान् जीवान् खादति स्म। तु किं भवति, सः तस्य बुभुक्षा एकस्य जन्तस्य जन्तोः भक्षणेन पूर्णा भवति। तथापि सः बहून् जन्तून् मारयति। समीचीनम्। यथा सिंहः अस्ति, तस्य बुभुक्षा एक सः अस्ति पशु अस्ति, एक पशोः भक्षणेन पूर्णं भवति। तथापि सः दो तीन चार को मरणं करोति। स्पष्टम्। तु एतत् दृष्ट्वा वनस्य पशवः, वने पशवः भवन्ति सर्वेपि मृगाः हरिणाः इतोपि भवन्ति, तु ते सर्वेपि चिन्तनं कृतवन्तः कि वयं सिंहस्य पार्श्वे, वनस्य नृपः अस्ति तस्य पार्श्वे गमिष्यामः, तत्र प्रार्थनां करिष्यामः कि हे महोदयः भवान् वनस्य राजा अस्ति। समीचीनम्। तु भवान् विना कारणेन अनेकान् जन्तून् मारयति, तु भवतः परिश्रमस्य आवश्यकता नास्ति, भवान् अत्रैव भवतु, स्वकीयगृहे एव भवतु, प्रत्येकस्मिन् दिने एकः पशु स्वयमेव आगमिष्यति। तु सिंहः प्रसन्नः अभवत्, बहु सम्यक् अस्ति, मम तु किमपि करणस्य आवश्यकता
नास्ति अहम् अत्रैव भविष्यामि प्रत्येकः आगच्छति अहम् तं खादामि सिंहः प्रसन्नः अभवत् एवं क्रमेण प्रतिदिनं क्रमः चलति समीचीनम् एकस्मिन् दिने एकस्य शशकस्य वारः क्रमः अगच्छत् समीचीनं शशकः हाँ तदेव हिंदी भाषायां समीचीनम् तो शशकः चिन्तितवान् मार्गे गच्छति तो गमन समये चिन्तयति ओ मम तो अभी बहुत जीना अस्ति है जीवितुम इच्छा अस्ति अद्य तो मृत्यु भविष्यति हे भगवान रक्षा करोतु समीचीनम् तो सा उपायं चिन्तयति चिन्तयति तो गमन समये मार्गे एकं कूपं पश्यति कूपः जलं निष्कासयति द्रोण्यां तो कूपं पश्यति तत्र स्वकीयं प्रतिबिम्बं पश्यति तस्य मनसि एकं चिन्तनम् आगच्छति तो सः विलम्बेन आनन्देन गच्छति ज्ञात्वा जानकर सः विलम्ब करोति पुनः तत्र सिंह बुभुक्षा लगति बहु क्रोधः आगच्छति सा वदति आगच्छतु अद्य अहं शशकम् अपि मारणं करोमि वने ये केऽपि जन्तवः सन्ति सर्वान् अद्यैव अहं सर्वनाशं करिष्यामि समीचीनं शशकः यदा सिंहस्य पार्श्वे गतवान् तु सिंहः क्रोधितः आसीत् सत्वान् रे शशकः तत्रैव तिष्ठतु तत्रैव तिष्ठतु किमर्थं विलम्बः अभवत् केन कारणेन विलम्बेन आगतवान् तदा शशक महोदय क्षमां याचे क्षमां याचे क्षमां करोतु अहं तु आगच्छन् एव आसम् अहं तु आगच्छामि परञ्च मार्गे एकः द्वितीयः सिंहः अमिलत् मिलितवान् समीचीनम् अप्सेर् यदा क्रोधितः आसीत् इतोपि क्रोधः आगच्छत् अहं तु एतस्य वनस्य राजा अस्मि द्वितीयः कः अभवत् समीचीनं स उक्तवान् कुत्र अस्ति सः स उक्तवान् तत्र अस्ति बहिः स उक्तवान् चलतु मया सह चलतु शशकः तत्र कूपसमीपे कूपः आसीत् कूपसमीपे नीतवान् उक्तवान् अत्र कूपे अस्ति पश्यतु समीचीनं ले गया इति तत्र नीतवान् पश्यतु सिंहः कूपे स्वप्रतिबिम्बं दृष्टवान् तस्य छाया दृश्यते प्रतिबिम्बं स उक्तवान् तस्य तत् क्रोधः आसीत् न तु क्रोधमध्ये मनुष्यस्य बुद्धिः नष्ट भवति तस्य चिन्तनम् एव नास्ति स भो तत्र द्वितीयः सिंहः अस्ति सः गर्जनां कृतवान् तु तस्य ध्वनिः तथा उपरि आगच्छति तत्र चित्रं दृश्यते स पुनः गर्जनां कृतवान् सः अपि तथैव भवति तत्र प्रतिक्रिया भवति ततः सः चिन्तितवान् अरे अहं तत्र अभिनयं करोतु अहं भवन्तं मारयिष्यामि सोपि तथा अहं भवन्तं मारयिष्यामि तदा सः उक्तवान् अहम् अधः अन्तः आगच्छामि सः तत्र कूर्दनं कृतवान् कूपे जलम् आसीत् तत्रैव मरणं अभवत् स्पष्टम् अस्तु तर्हि एकं लघुकथां वयं निर्माणं कुर्मः समीचीनम् अहं वदामि एकं वनम् आसीत् ये वाली कहानी न बोलना अस्ति द्वितीयवाक्य एकं वनम् आसीत् द्वितीयवाक्ये कः वदिष्यति तत्र वृक्षा स्म आसन् तत्र वृक्ष एकः वनम् आसीत् तत्र वृक्षाः आसन् अग्रे वृक्षस्य निकटे अनेक जीव आसीत् अस्तु तत् एकमेव वदन्तु चेत् इतोपि भ्रमः भविष्यति न वाक्यत्रयमपि वदनीयम् एकं वनम् आसीत् वने वृक्षाः आसन् तत्र वृक्षे वृक्षस्य निकटे अनेकाः जीवाः आसन् अग्रे वृक्षः
विषयः बृहत् अस्ति तत्र एकं सर्पं वसति वसति स्टार्ट से बताओ कहाँ से कथा प्रारंभ होगा एकं वनम् अस्ति बहुत सुंदर तत्र विषयः अस्ति अनेकः विषयः अस्ति वृक्षः एकः विषयः जीवासन द्वितीयबिले मूषकः आसीत् बहु सुवर्णम् इतोपि अग्रे इदानीं चेलेञ्ज् अस्ति वनमस्ति वने अनेकं वृक्षम् अस्ति सन्ति अस्तु वृक्षे भिन्नम् अनेक जीवाः निवास करोति वृक्षे समीपे एकं विलमस्ति विलं मध्ये एकं सर्पं निवास करोति निवास करोति द्वितीयबिले मूषकम् अस्ति अस्ति एकदिनं सर्पं मूषकं खादति यदि भवान् न पश्यति शक्नोमि तत्र उपविशति हिन्दी में काफी सुना होंगे चंदन है इस देश शत्रुपरा च बाला देवी स्वरूपा यत्र च बाला देवी
अद्य वयं पठितवन्तः
भवन अभवन पुत्र अभवन शब्दस्य प्रयोगं कुत्र भविष्यति कृतवान् शब्दस्य कृतवन्तः कुत्र श्वः श्रीलंका दक्षिण अफ्रीका च क्रिकेट विश्व कप विश्व प्रतियोगितायां क्रीडिष्यन्ति भारतीय महिला हॉकी टीम विश्व हॉकी लीग द्वितीय चक्रे विजयी अभवत् नरेंद्र मोदी महोदय महोदयः साधुवादं दत्तवान् इति कोपि कोई हास्य गुलिका कोई जोक कोई गीतम कोई वाक्यम कोई सुभाषितम सुभाषितम वक्तुम इच्छति किल सुभाषितम सुभाषितम कोई अच्छा श्लोक येषां न विद्या येषां न विद्या न तपो न दानम न तपो न दानम ज्ञानं न शीलं ज्ञानं न शीलं न गुणो न धर्मः न गुणो न धर्मः ते मर्त्य लोके भूतार भूता मनुष्य रूपेण मनुष्य रूपेण मृगाश करन्ति मृगाश करन्ति ये शाम जिसके पास न विद्या है ये शाम न विद्या न तपो न दानम ज्ञानम नास्ति शीलम नास्ति धर्म नास्ति ते अस्य भूलोके पशु समान चरति चरन्ति ते जनाः भार समानम् सन्ति बहुत बहुत धन्यवाद श्वः कः कः सुभाषितं वदिष्यन्ति सम्यक् अस्ति किं कौन् कौन् बोलेन्ति कः कः सुभाषितं वदिष्यति पल्लवः ब्रजेन्द्रः निर्भर्तः अस्तु अभी और तीन दिन बाकी हैं टीचिंग जो स्पीड है सबने कहते अहमदाबाद से मेरा शुक्रवासरे दीक्षा समारोह करती लिया है क्या कुछ स्क्रिप्ट प्रेजेंट करने के लिए स्क्रिप्ट नाटक उत्तराखंड संस्कृत विश्वविद्यालय उपकुलपति प्रोफेसर महावीर अग्रवाल महोदय अतिथि भाषण भविष्य उपनिदेशक महोदय भारतीय प्रबंध संस्था दुर्गी अथवा निदेशक महोदय आगमिष्यति इति अहं चिन्तयामि आपके तरफ से कुछ अभी से जब प्रयत्न करेंगे तब तक कुछ हो जाएगा यह प्रोफेसर अनुप्रिय महोदय से अतिथि भाषण है कहा कहा आसीत कौन कौन से कल के लेक्चर में आसन कहा कहा आसीत आसीत के के आसन कहा कहा आसीत कहा कहा आसीत के के कथम आसीत वीडियो लेक्चर अपलोड कुतवन तह शेयर कर दो शेयर शेयरिंग निकल रहा है यदि ना चलती वायरल सर्वे चला मामा सजेशंस और किसी में किसी तरफ से क्लासेस के बारे में सबके पास ईमेल मिल रहा है क्या अब जहाँ विद्युत पत्र में पश्चात के विद्युत पत्र प्राप्त एकं द्वे अहं वदामि मिलित्वा गायामः एकं द्वे
धन्यवाद पुनर्मिला शुभरात्रि।